Hare Krishna. We are learning Srimad Bhagavatam. We are in the 11th canto, important verses. Let us learn the shloka 11.5.42. All of you repeat after me. Swapada Swapadamoolam bhajataha bhajataha priyasya priyasya tyakta tyakta anya anya bhavasya bhavasya harihi harihi para ishaha para ishaha vikarma vikarma yat cha yaccha utpatitam utpatitam katanchit kathঞ্চিত dunoti dhunoti sarvam sarvam hridi hridi sannivishtaha. sannivishtaha. Let us see the translation. One who has thus given up all other engagements and has taken full shelter at the lotus feet of Hari, the Supreme Personality of Godhead, is very dear to the Lord. Indeed, if such a surrendered soul accidentally commits some sinful activity, the Supreme Personality of Godhead, who is seated within everyone's heart, immediately takes away the reaction to such sin. अभी हम श्लोक लेंगे लाइन बाय लाइन. स्वपादमूलं भजत प्रियस्य त्यक्त्यान्य भावस्य हरि परेशः. When you say in the shloka, you say as pareshaha only. Need not break it. Vikarma yachotpatitam katanchid. vikarma Dunoti sarvam hridi sannivishtaha. dhunoti sarvam दो लाइन. स्वपादमूलं भजत प्रियस्य त्यक्त्यान्य भावस्य हरिपरेशः. स्वपादमूलं परेशः. विकर्म यच्चोत्पतितं कथंचिद् धुनोति सर्वं हृदि सन्निविष्टः. विकर्म पूरा श्लोक. स्वपादमूलं भजत प्रियस्य त्यक्त्यान्य भावस्य हरिपरेशः. विकर्म यच्चोत्पतितं कथंचिद् धुनोति सर्वं हृदि सन्निविष्टः.
This shloka is in Trishtup Chandas, so accordingly chant after me. Swapadamoolam bhajata priyasya स्वपादमूलं भजत प्रियस्य Swapadamoolam bhajata priyasya स्वपादमूलं भजत प्रियस्य त्यक्तान्य bhavasya haripareshah त्यक्तान्यभावस्य त्यक्तान्य bhavasya haripareshah विकर्म यच्चोत्पतितं कथञ्चेत् विकर्म यच्चोत्पतितं कथञ्चेत् धुनोति सर्वं हृदि सन्निविष्टः धुनोति सर्वं हृदि सन्निविष्टः दो लाइन स्वपादमूलं भजत प्रियस्य त्यक्तान्यभावस्य हरिपरेशः स्वपादमूलं भजत प्रियस्य भावस्य हरिपरेशः स्वपादमूलं भजत प्रियस्य त्यक्तान्यभावस्य हरिपरेशः स्वपादमूलं भजत प्रियस्य त्यक्तान्यभावस्य हरिपरेशः विकर्म यच्चोत्पतितं कथञ्चेत् धुनोति सर्वं हृदि सन्निविष्टः विकर्म विकर्म यच्चोत्पतितं कथञ्चेत् धुनोति सर्वं हृदि सन्निविष्टः विकर्म पूरा श्लोक स्वपादमूलं भजत प्रियस्य त्यक्तान्यभावस्य हरिपरेशः विकर्म यच्चोत्पतितं कथञ्चेत् धुनोति सर्वं हृदि सन्निविष्टः स्वपादमूलं भजत प्रियस्य कर्म One more time. स्वपादमूलं भजत प्रियस्य त्यक्तान्यभावस्य हरिपरेशः विकर्म यच्चोत्पतितं कथञ्चेत् धुनोति सर्वं हृदि सन्निविष्टः स्वपादमूलं भजत प्रियस्य त्यक्तान्यभावस्य हरिपरेशः विकर्म यच्चोत्पतितं कथञ्चेत् धुनोति सर्वं हृदि सन्निविष्टः। अगला श्लोक लेंगे 11.9.29. Repeat after me. Labdva लब्ध्वा tu durlabham
तु दुर्लभम इदम इदम बहु बहु संभव संभव अन्ते अन्ते मानुष्यम मानुष्यम् अर्थदम अर्थदम् अनित्यम अनित्यम् अपि इह अपि इह धीरः धीरः तूर्णम् तूर्णम् यतेत यतेत न पतेत् न पतेत् अनुमृत्युः अनुमृत्युः यावत् यावत् निःश्रेयसाय निःश्रेयसाय विषयः विषयः खलु खलु सर्वतः सर्वतः स्यात्. स्यात्. Let us see the translation. After many births and deaths, रो रहा बहुत आप सिर मारता थल्ले गाल सुनी कान लाई कान ला दो मिनट पूरी चौधरी after many births and deaths, one achieves the rare human form of life, which, although temporary, offers one the opportunity to attain the highest perfection. Thus, a sober human being should quickly endeavor for the ultimate perfection of life, as long as his body, which is always subject to death, has not fallen down and died. After all, sense gratification is available even in the most abominable species of life, whereas Krishna consciousness is possible only for a human being. श्लोक सीखेंगे पहले प्रोस मोड में. All of you listen and chant properly after me. लब्ध्वा सुदुर्लभम इदम बहु संभवान्ते. लब्ध्वा सुदुर्लभम् इदं बहु संभवान्ते. थोड़ा बड़ा श्लोक है, ईच लाइन 2 बार बोलती. लब्ध्वा सुदुर्लभम इदम बहु संभवान्ते. लब्ध्वा सुदुर्लभम् इदं बहु संभवान्ते. मानुष्यम अर्थदम अनित्यम अपीह धीरः. मानुष्यम् अर्थदम् अनित्यम् धीरः. मानुष्यम अर्थदम अनित्यम अपीह धीरः. मानुष्यम् अर्थदम् अनित्यम् धीरः. तूर्णं यतेत न पटेत् अनुमृत्यु यावन्. तूर्णं यतेत न पतेत् अनुमृत्य यावन्. तूर्णं यतेत न पतेद् अनुमृत्यु यावन्. तूर्णं यतेत न पतेत् अनुमृत्य यावन्. I'm sorry, last word you should pronounce as yavad. Okay, that is the root word if I'm correct. थोड़ा नीचे देखो, या वर्ड क्या है यावन.
Yavat hai, yavat will become yavad. Yes, yavad is correct. Prabhuji. Yeah, but it will become in shloka yavad. So yavad is correct. Okay. One more time I will take that line. Tornam yatet na patet anumritya yavad. Turnam yatet यावत् निःश्रेयसाय विषय खलु सर्वतस्यात्. निःश्रेयसाय निःश्रेयसाय विषय खलु सर्वतस्यात्. निःश्रेयसाय अभी दो लाइन बोलेंगे. लब्ध्वा सुदुर्लभम इदं बहु संभवान्ते मानुष्यम अर्थदम अनित्यम अपीह धीरः. लब्ध्वा सुदुर्लभम् इदं बहुसंभवान्ते मानुष्यम् अर्थम् अनित्यम् इह धीरः. तूर्णं यतेत न पतेद अनुमृत्यु यावद निःश्रेयसाय विषय खलु सर्वतस्यात्. तूर्णं यतेन न पतेत् श्रेयसाय विषयः सर्वतः स्यात्. मैं पूरा श्लोक उस मोड में बोल रहा हूँ, सुनकर अच्छी तरह से दोहराना. लब्ध्वा सुदुर्लभम इदं बहु संभवान्ते मानुष्यम अर्थदम अनित्यम अपीह धीरः. तूर्णम यतेत न पतेद अनुमृत्य यावद निःश्रेयसाय विषय खलु सर्वतस्यात्. लब्ध्वा सुदुर्लभम् इदं बहुसंभवान्ते मानुष्यम् अर्थदम् अनित्यम् अपीह धीरः. तूर्णं यतेत न पतेत् श्रेयसाय विषयः खलु सर्वतः स्यात्. This shloka in tune form we will learn next time. So now I will revise the previous shloka learned today once. एक बार वो दिखा दें. देवर्षि भूताप्त नृणां पितॄणां न किंकरो नायं ऋणी च राजन्. सर्वात्मना यः शरणं शरण्यं गतो मुकुन्दं परिहृत्य कर्तम्. स्वपादमूलं भजत प्रियस्य त्यक्तान्यभावस्य हरिपरेशः. विक्रमयच्चोत्पतितं कथञ्चित् धुनोति सर्वं हृदि सन्निविष्टः. This we will learn next time. Hare Krishna, Hare Krishna, कृष्णा हरे कृष्णा Krishna Krishna, Hare Hare, कृष्ण कृष्ण हरे हरे Hare Rama, Hare Rama, हरे राम हरे राम Rama Rama, Hare Hare. राम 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 राम